शय्योरावुणीमहे गातुं यज्ञायां गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो हस्तद्विपदे सं चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। सहस्रजेरुषा पुरुषः सहस्राक्षसहस्रपादु स भूमिं विश्वतो वृत्वा अत्यतिष्ठध्वसाङ्गुलं पुरुष एवेदहं सर्वं यद्भूतं यच्च भव्यम् उतामुतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा। अतोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामतं दिवि त्रिपादोऽध्वउदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विस्वन्यक्रामतो शासनानसने अभि तस्माद्विराडजायता विराजोऽधिपूरुषः स जातोऽत्यरश्चत पश्चाद्भूमिमदो पुरः यत्पुरुषेणाहविषा देवा यज्ञमतन्वत वसन्तोऽस्यासेदाज्यं ग्रीष्म इद्मः शरद्दभिः सप्तास्यासन् परिदयः त्रिसप्तसमितकृताः देवा यद्यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं भर्यशि प्रोक्षन् पुरुषं जातमग्रतः तेन देवाय शन्त साध्या रसयश्च ये तस्मादिज्ञाः सर्वहुतः। रुजः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद् यजस्तस्मादजायत तस्मादस्वाजायन्त एके चोभयादतः गावोह जज्ञिरे तस्माद् तस्माज्जाता जावयः यत्पुरुषं यततुः कदिदा व्यकल्पयन् मुखं किमस्य कौ बाहु कावोरूपाधावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः होरो तदस्य यद्वयस्यः पद्भ्यागुं शूद्रोऽजायत चन्द्रमा मनसो जातः चक्षुः सूर्योऽजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽद्यौ समवर्तत पद्भ्यां भूमिर्द्विजस्तोत्रात् तदा लोकागं अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदास्ते ज्ञाता पुरस्ताद्यमुदा जहार सक्रप्रविद्वान् प्रतिशश्चतस्रः तमेवं विद्वानमृते भवति नान्यपन्धायनाय विद्यते। यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सजन्ते यत्र पूर्वे साध्यासन्ति देवाः अद्यः सम्भूतपृथिव्यैरसाश्च विश्वकर्मणः समवर्तदादि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृते भवति नान्यपन्था विद्यते जनाय। प्रजापतिश्चरति गर्भेऽन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदः यो देवेभ्यातवति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः। नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवाग्रे तद्ब्रुवन् यस्मैवं ब्राह्मणो विद्यात् तस्य देवासन्वसे ह्रेश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्यात्ता इष्टं मनीषाणाम् अमं मनीषाणां सर्वं मनीषाणाम्। அரோஹர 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 வெற்றிவேல் முருகனுக்கு அரோஹர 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 அரோஹர. हिरण्यपात्रं मदोपूर्णं ददाति अतभ्योधानेति एकदा ब्राह्मणोपहारति एकदेव यजमानायस्तेजो ददाति।